नमो नमस्ते या श्री स्वयं सुकृतिना भवने स्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजन प्रभवस्य लज्जाम् तां त्वां न तस्म परिपालय देवी विश्वम् वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरणे त्र्यम्बके गौरी नारायणी नमोऽस्तुते अनेन कृतेन पूजनेन श्रीगणेशाम्बिके प्रियतां न मम पञ्चगणाना पूजना हरिः ओम् आयङ्गो वृणीरग्नमिदधन्मातरं पुरः